श्री अनंत कृष्ण वरदराजाष्टकम् श्री भूमि नीला परिसेव्यमान मनंत कृष्णं वरदाख्य विष्णु अघोघ विध्वंसकरं जनानाम् अघं हरेशं प्रभजे सदाहम् तिष्ठन् स्वधिषिणे परितो विपश्यन् आनन्दयन् स्वानविराममूर्त्या योगं हरग्राम जनान् पुनीते यनन्तकृष्णं वरदेशमीडे भक्तान् जनान् पालनदक्षमेकं विभुं श्रियाश्लीष्यतनुं महान्तं सुपर्णपक्षो परिरोचमानं मनन्तकृष्णं वरदेशमीडे सूर्यस्य कान्त्या सदृशैर्विराजत् रत्नैः समालङ्कृतवेशभूषं तमो विनाशाय मुहुर्मुहुत्वा मनन्तकृष्णं वरदेशमीडे अनंत संसार समुद्रतार नौकायितं श्रीपतिमाननाब्जम् अनंत भक्तेः परिदृश्यमान मनन्तकृष्णं वरदेशमीडे नमन्ति देवाः सततं यमेव किरीटिनं गदिनं चक्रिणं तं वैखानसैः सूरिभिरर्चयन्त मनन्तकृष्णं वरदेशमीडे तनोति देवः कृपया वरान्यो चिरायुषं भूतिमनन्यसिद्धिं तं देवदेवं वरदानदक्षं मनन्तकृष्णं वरदेशमीडे कृष्णं नमस्कृत्य महामुनीन्द्राः स्वानन्दतुष्टा विगतान्यवाचः तं स्वानुभूत्ये भवपाद्मवन्द्यं मनन्तकृष्णं वरदेशमीडे अनन्तकृष्णंश कृपावलोका दघं हरग्रामजदीक्षितेन सुसूक्तिमालां रचितां मनोज्ञां गृह्णातु देवो वरदेशविष्णुः। श्री अनंत स्तोत्रम् येनेदं जगदखिलं धृतं विधात्रा विश्वं यज्जठरगतं युगान्तकाले यो वेदानवति तमेत्यमस्य रूपं तं देवं शरणमहं गतोऽस्म्यनन्तम् यो लोकानसृजदनाद्यनन्तरूपो विश्वात्मा विगततमो रजो विरीड्यः घृत्तो मां कमठवपुमेहिं सृजन्तां तं देवं शरणमहं गतोऽस्म्यनन्तम् यः पृथिवीमसुरभयाद्रसातलस्था मुद्धरतुं खुरनिकरक्षतासुरोघः वाराहिं तनुमभजत्रयी निवासं स्तं देवं शरणमहं गतोऽस्म्यनन्तम् हैरण्यं कुलिशदृढं पुरा नखाग्रै वक्षो यः सपतिविदारयाश्चकार प्रह्लादप्रियहितकृन्नृसिंहरूप स्तं देवं शरणमहं गतोऽस्म्यनन्तम् स्वरलोकस्थितिकरणाय यो धरित्री त्रेधा विक्रमितुमयाच्चता सुरेशं भूत्वा वामनतनूरीश्वरं सुराणां तं देवं शरणमहं
गतोऽस्म्यनन्तं यः शत्रं निहितपरश्वधेन सर्वं छित्त्वा तत्स्यतजलेन करमपित्र्यं चक्रे विक्रमविभवैकसम्पदीड्य स्तं देवं शरणमहं गतोऽस्म्यनन्तं यो लोकत्रयवनवह्निमीश्वराणां मीशानो दशवदनं रणे निहन्तुं रामो दाशरथिर्भूदुदारवीर्यं स्तं देवं शरणमहं गतोऽस्म्यनन्तं यः पृथिवीमसुरभरात्तिभङ्गुरार्तां मुद्धरतुं मुसलहलायुधो बभूव कालिन्दीकर्षणदर्शितातिवीर्यं स्तं देवं शरणमहं गतोऽस्म्यनन्तं कंसादिस्त्रिदशरिपूनपाचिकीर्षुर् यः पृथिव्यामिह यदुनन्दनो बभूव बालार्कयुतिविकसत्सरोजवक्त्रं तं देवं शरणमहं गतोऽस्म्यनन्तं पाषण्डानकलिकलुषीकृतस्वधर्मा निःशेषं सपदि निराकरिष्णोरिरीशः यः कल्की भवति नितान्तघोररूपं तं देवं शरणमहं गतोऽस्म्यनन्तं श्रीभूमिनीला परिसेव्यमाना मनन्तकृष्णं वरदाख्यविष्णुम् अघोघविध्वंसकरं जनानाम् अघं हरेशं प्रभजे सदाहम् तिष्ठन् स्वधिषिणे परितो विपश्यन् आनन्दयन् स्वानविराममूर्त्या योगं हरग्रामजनान् पुनीते यनन्तकृष्णं वरदेशमीडे भक्तान् जनान् पालनदक्षमेकं विभुं श्रियाश्लीष्यतनुं महान्तं सुपर्णपक्ष्यो परिरोचमानं मनन्तकृष्णं वरदेशमीडे सूर्यस्य कान्त्या सदृशैर्विराजत् रत्नैः समालङ्कृतवेशभूषं तमो विनाशाय मुहुर्मुहुत्वा मनन्तकृष्णं वरदेशमीडे अनन्तसंसारसमुद्रतारा नौकायितं श्रीपतिमाननाब्जम् अनन्तभक्तेः परिदृश्यमानं मनन्तकृष्णं वरदेशमीडे नमन्ति देवाः सततं यमेव किरीटिनं गदिनं चक्रिणं तं वैखानसैः सूरिभिरर्चयन्ता मनन्तकृष्णं वरदेशमीडे तनोति देवः कृपया वरान्यो चिरायुषं भूतिमनन्यसिद्धिं तं देवदेवं वरदानदक्षं मनन्तकृष्णं वरदेशमीडे कृष्णं नमस्कृत्य महामुनीन्द्राः स्वानन्दतुष्टा विगतान्यवाचः तं स्वानुभूत्ये भवपाद्मवन्द्यं मनन्तकृष्णं वरदेशमीडे अनन्तकृष्णस्य कृपावलोका दघं हरग्रामजदीक्षितेन सुसूक्तिमालां रचितां मनोज्ञां गृह्णातु देवो वरदेशविष्णुः।
श्री अनंत स्तोत्रम् येनेदं जगदखिलं धृतं विधात्रा विश्वं यज्जठरगतं युगान्तकाले यो वेदानवतितमेत्यमस्य रूपं तं देवं शरणमहं गतोऽस्म्यनन्तं यो लोकानसृजदनाद्यनन्तरूपो विश्वात्मा विगततमो रजो विरीड्यः घृतो मां कमठवपुमेहिं सृजन्तं तं देवं शरणमहं गतोऽस्म्यनन्तं यः पृथिवीमसुरभयाद्रसातलस्था मुद्धरतुं खुरनिकरक्षतासुरोघः वाराहिं तनुमभजत्रयी निवासं देवं शरणमहं गतोऽस्म्यनन्तं हैरण्यं कुलिशदृढं पुरा नखाग्रै वक्षो यः सपतिविदारयाश्चकार प्रह्लादप्रियहितकृन्नृसिंहरूपं देवं शरणमहं गतोऽस्म्यनन्तं स्वरलोकस्थितिकरणाय यो धरित्री त्रेधा विक्रमितुमयाच्चता सुरेशं भूत्वा वामनतनूरीश्वरं सुराणां तं देवं शरणमहं गतोऽस्म्यनन्तं यः शत्रं निहितपरश्वधेन सर्वं छित्त्वा तत्स्यतजलेन करमपित्र्यं चक्रे विक्रमविभवैकसम्पदीड्य स्तं देवं शरणमहं गतोऽस्म्यनन्तं यो लोकत्रयवनवह्निमीश्वराणां मीशानो दशवदनं रणे निहन्तुं रामो दाशरथिर भूदुदारवीर्यं स्तं देवं शरणमहं गतोऽस्म्यनन्तं यः पृथिवीमसुरभरात्तिभङ्गुरार्ता मुद्धरतुं मुसलहलायुधो बभूव कालिन्दीकर्षणदर्शितातिवीर्यं स्तं देवं शरणमहं गतोऽस्म्यनन्तं कंसादिस्त्रिदशरिपूनपाचिकीर्षुर् यः पृथिव्यामिह यदुनन्दनो बभूव बालार्कयुतिविकसत्सरोजवक्त्रं तं देवं शरणमहं गतोऽस्म्यनन्तं पाषण्डानकलिकलुषीकृतस्वधर्मा निःशेषं सपदि निराकरिष्णोरिरीशः यः कल्की भवति नितान्तघोररूपं तं देवं शरणमहं गतोऽस्म्यनन्तं श्रीभूमिनीला परिसेव्यमाना मनन्तकृष्णं वरदाख्यविष्णुं अघोघविध्वंसकरं जनानाम् अघं हरेशं प्रभजे सदाहं तिष्ठन् स्वधिषिणे परितो विपश्यन् आनन्दयन् स्वानविराममूर्त्यां योगं हरग्रामजनान् पुनीते यनन्तकृष्णं वरदेशमीडे भक्तान् जनान् पालनदक्षमेकं विभुं श्रियाश्लीष्यतनुं महान्तं सुपर्णपक्षो परिरोचमानं मनन्तकृष्णं वरदेशमीडे सूर्यस्य कान्त्या सदृशैर्विराजत् रत्नैः समालङ्कृतवेशभूषं तमो विनाशाय मुहुर्मुहुत्वा मनन्तकृष्णं
वरदेशमीडे अनंत संसार समुद्रतार नौकायितं श्रीपतिमाननाब्जम् अनंत भक्तेः परिदृश्यमान मनंत कृष्णं वरदेशमीडे नमन्ति देवाः सततं यमेव किरीटिनं गदिनं चक्रिणं तं वैखानसैः सूरिभिरर्चयन्ता मनन्त कृष्णं वरदेशमीडे तनोति देवः कृपया वरान्यो चिरायुषं भूतिमनन्यसिद्धिं तं देवदेवं वरदानदक्षं मनन्तकृष्णं वरदेशमीडे कृष्णं नमस्कृत्य महामुनीन्द्राः स्वानन्दतुष्टा विगतान्यवाचः तं स्वानुभूत्ये भवपाद्मवन्द्यं मनन्तकृष्णं वरदेशमीडे अनन्तकृष्णस्य कृपावलोका दघंहरग्रामजदीक्षितेन सुसूक्तिमालां रचितां मनोज्ञां गृह्णातु देवो वरदेश विष्णुः। श्री अनंत स्तोत्रम् येनेदं जगदखिलं धृतं विधात्रा विश्वं यज्जठरगतं युगान्तकाले यो वेदानवतितमेत्यमस्य रूपं तं देवं शरणमहं गतोऽस्म्यनन्तम् यो लोकानसृजदनाद्यनन्तरूपो विश्वात्मा विगततमो रजो विरीड्यः घृत्तो मां कमठवपुमेहिं सृजन्तां तं देवं शरणमहं गतोऽस्म्यनन्तम् यः पृथिवीमसुरभयाद्रसातलस्था मुद्धरतुं खुरनिकरक्षतासुरोघः वाराहिं तनुमभजत्रयीनिवासं स्तं देवं शरणमहं गतोऽस्म्यनन्तम् हैरण्यं कुलिशदृढं पुरा नखाग्रै वक्षो यः सपतिविदारयाश्चकार प्रह्लादप्रियहितकृन्नृसिंहरूपा स्तं देवं शरणमहं गतोऽस्म्यनन्तम् स्वरलोकस्थितिकरणाय यो धरित्री त्रेधा विक्रमितुमयाच्चता सुरेशं भूत्वा वामनतनूरीश्वरं सुराणां तं देवं शरणमहं गतोऽस्म्यनन्तम् यः शत्रं निहितपरश्वधेन सर्वं छित्त्वा तत्स्यतजलेन करमपित्र्यं चक्रे विक्रमविभवैकसम्पदीड्य स्तं देवं शरणमहं गतोऽस्म्यनन्तम् यो लोकत्रयवनवह्निमीश्वराणां मीशानो दशवदनं रणे निहन्तुं रामो दाशरथिर भूदुदारवीर्यं स्तं देवं शरणमहं गतोऽस्म्यनन्तम् यः पृथिवीमसुरभरात्तिभङ्गुरार्ता मुद्धरतुं मुसलहलायुधो बभूव कालिन्दीकर्षणदर्शितातिवीर्यं स्तं देवं शरणमहं गतोऽस्म्यनन्तम् कंसादिस्त्रिदशरिपूनपाचिकीर्षुर् यः पृथिव्यामिह यदुनन्दनो बभूव बालार्कयुतिविकसत्सरोजवक्त्रं तं देवं शरणमहं
गतोऽस्म्यनन्तम् पाषण्डानकलिकलुषीकृतस्वधर्मा निःशेषं सपदि निराकरिष्णोरिरीशः यः कल्की भवति नितान्तघोररूपं तं देवं शरणमहं गतोऽस्म्यनन्तम् श्रीभूमिनीला परिसेव्यमाना मनन्तकृष्णं वरदाख्यविष्णुम् अघोघविध्वंसकरं जनानाम् अघं हरेशं प्रभजे सदाहम् तिष्ठन् स्वधिषिणे परितो विपश्यन् आनन्दयन् स्वानविराममूर्त्यां योगं हरग्रामजनान् पुनीते ह्यनन्तकृष्णं वरदेशमीडे भक्तान् जनान् पालनदक्षमेकं विभुं श्रियाश्लीष्यतनुं महान्तं सुपर्णपक्षो परिरोचमानं मनन्तकृष्णं वरदेशमीडे सूर्यस्य कान्त्या सदृशैर्विराजत् रत्नैः समालङ्कृतवेशभूषं तमो विनाशाय मुहुर्मुहुत्वा मनन्तकृष्णं वरदेशमीडे अनन्तसंसारसमुद्रतार नौकायितं श्रीपतिमाननाब्जम् अनन्तभक्तेः परिदृश्यमानं मनन्तकृष्णं वरदेशमीडे नमन्ति देवाः सततं यमेव किरीटिनं गदिनं चक्रिणं तं वैखानसैः सूरिभिरर्चयन्ता मनन्तकृष्णं वरदेशमीडे तनोति देवः कृपया वरान्यो चिरायुषं भूतिमनन्यसिद्धिं तं देवदेवं वरदानदक्षं मनन्तकृष्णं वरदेशमीडे कृष्णं नमस्कृत्य महामुनीन्द्राः स्वानन्दतुष्टा विगतान्यवाचः तं स्वानुभूत्ये भवपाद्मवन्द्यं मनन्तकृष्णं वरदेशमीडे अनन्तकृष्णस्य कृपावलोका दघं हरग्रामजदीक्षितेन सुसूक्तिमालां रचितां मनोज्ञां गृह्णातु देवो वरदेशविष्णुः। श्री अनन्तस्तोत्रम् येनेदं जगदखिलं धृतं विधात्रा विश्वं यज्जठरगतं युगान्तकाले यो वेदानवतितमेत्यमस्य रूपं तं देवं शरणमहं गतोऽस्म्यनन्तम् यो लोकानसृजदनाद्यनन्तरूपो विश्वात्मा विगततमो रजो विरीड्यः घृत्तो मां कमठवपुमेहिं सृजन्तां तं देवं शरणमहं गतोऽस्म्यनन्तं यः पृथिवीमसुरभयाद्रसातलस्था मुद्धरतुं खुरनिकरक्षतासुरोघः वाराहिं तनुमभजत्रयीनिवासं स्तं देवं शरणमहं गतोऽस्म्यनन्तं हैरण्यं कुलिशदृढं पुरा नखाग्रै वक्षो यः सपतिविदारयाश्चकार प्रह्लादप्रियहितकृन्नृसिंहरूपा स्तं देवं शरणमहं गतोऽस्म्यनन्तं
स्वरलोकस्थितिकरणाय यो धरित्री त्रेधा विक्रमितुमयाच्यता सुरेशं भूत्वा वामनतनूरीश्वरं सुराणां तं देवं शरणमहं गतोऽस्म्यनन्तं। यः शत्रं निहितपरश्वधेन सर्वं छित्त्वा तत्स्यतजलेन करमपित्र्यं चक्रे विक्रमविभवैकसम्पदीड्य स्तं देवं शरणमहं गतोऽस्म्यनन्तं। यो लोकत्रयवनवह्निमीश्वराणां मीशानो दशवदनं रणे निहन्तुं रामो दाशरथिर भूदुदारवीर्यं स्तं देवं शरणमहं गतोऽस्म्यनन्तं। यः पृथिवीमसुरभरात्तिभङ्गुरार्तां मुद्धरतुं मुसलहलायुधो बभूव कालिन्दीकर्षणदर्शितातिवीर्यं स्तं देवं शरणमहं गतोऽस्म्यनन्तं। कंसादिस्त्रिदशरिपूनपाचिकीर्षुर् यः पृथिव्यामिह यदुनन्दनो बभूव बालार्कयुतिविकसत्सरोजवक्त्रं तं देवं शरणमहं गतोऽस्म्यनन्तं। पाषण्डानकलिकलुषीकृतस्वधर्मा निःशेषं सपदि निराकरिष्णोरिरीशः यः कल्की भवति नितान्तघोररूपं तं देवं शरणमहं गतोऽस्म्यनन्तं। श्रीभूमिनीला परिसेव्यमाना मनन्तकृष्णं वरदाख्यविष्णुम् अघोघविध्वंसकरं जनानाम् अघं हरेशं प्रभजे सदाहं तिष्ठन् स्वधिषिणे परितो विपश्यन् आनन्दयन् स्वानविराममूर्त्यां योगं हरग्रामजनान् पुनीते यनन्तकृष्णं वरदेशमीडे भक्तान् जनान् पालनदक्षमेकं विभुं श्रियाश्लीष्यतनुं महान्तं सुपर्णपक्षो परिरोचमानं मनन्तकृष्णं वरदेशमीडे सूर्यस्य कान्त्या सदृशैर्विराजत् रत्नैः समालङ्कृतवेशभूषं तमो विनाशाय मुहुर्मुहुत्वा मनन्तकृष्णं वरदेशमीडे अनन्तसंसारसमुद्रतार नौकायितं श्रीपतिमाननाब्जम् अनन्तभक्तेः परिदृश्यमानं मनन्तकृष्णं वरदेशमीडे नमन्ति देवाः सततं यमेव किरीटिनं गदिनं चक्रिणं तं वैखानसैः सूरिभिरर्चयन्ता मनन्तकृष्णं वरदेशमीडे तनोति देवः कृपया वरान्यो चिरायुषं भूतिमनन्यसिद्धिं तं देवदेवं वरदानदक्षं मनन्तकृष्णं वरदेशमीडे कृष्णं नमस्कृत्य महामुनीन्द्राः स्वानन्दतुष्टा विगतान्यवाचः तं स्वानुभूत्ये भवपाद्मवन्द्यं मनन्तकृष्णं वरदेशमीडे
अनन्तकृष्णस्य कृपावलोका दघं हरग्रामजदीक्षितेन सुसूक्तिमालां रचितां मनोज्ञां गृह्णातु देवो वरदेश विष्णुः। श्री अनंत स्तोत्रम्। येनेदं जगदखिलं धृतं विधात्रा विश्वं यज्जठरगतं युगान्तकाले यो वेदानवतितमेत्यमस्य रूपं तं देवं शरणमहं गतोऽस्म्यनन्तम्। यो लोकानसृजदनाद्यनन्तरूपो विश्वात्मा विगततमो रजो विरीड्यः घृत्तो मां कमठवपुमेहिं सृजन्तां तं देवं शरणमहं गतोऽस्म्यनन्तम्। यः पृथिवीमसुरभयाद्रसातलस्था मुद्धरतुं खुरनिकरक्षतासुरोघः वाराहिं तनुमभजत्रयीनिवासं स्तं देवं शरणमहं गतोऽस्म्यनन्तम्। हैरण्यं कुलिशदृढं पुरा नखाग्रै वक्षो यः सपतिविदारयाश्चकार प्रह्लादप्रियहितकृन्नृसिंहरूपा स्तं देवं शरणमहं गतोऽस्म्यनन्तम्। स्वरलोकस्थितिकरणाय यो धरित्री त्रेधा विक्रमितुमयाच्चता सुरेशं भूत्वा वामनतनूरीश्वरं सुराणां तं देवं शरणमहं गतोऽस्म्यनन्तम्। यः शत्रं निहितपरश्वधेन सर्वं छित्त्वा तत्स्यतजलेन करमपित्र्यं चक्रे विक्रमविभवैकसम्पदीड्य स्तं देवं शरणमहं गतोऽस्म्यनन्तम्। यो लोकत्रयवनवह्निमीश्वराणां मीशानो दशवदनं रणे निहन्तुं रामो दाशरथिर भूदुदारवीर्यं स्तं देवं शरणमहं गतोऽस्म्यनन्तम्। यः पृथिवीमसुरभरात्तिभङ्गुरार्ता मुद्धरतुं मुसलहलायुधो बभूव कालिन्दीकर्षणदर्शितातिवीर्यं स्तं देवं शरणमहं गतोऽस्म्यनन्तम्। कंसादिस्त्रिदशरिपूनपाचिकीर्षुर् यः पृथिव्यामिह यदुनन्दनो बभूव बालार्कयुतिविकसत्सरोजवक्त्रं तं देवं शरणमहं गतोऽस्म्यनन्तम्। पाषण्डानकलिकलुषीकृतस्वधर्मा निःशेषं सपदि निराकरिष्णोरिरीशः यः कल्की भवति नितान्तघोररूपं तं देवं शरणमहं गतोऽस्म्यनन्तम्। श्रीभूमिनीला परिसेव्यमाना मनन्तकृष्णं वरदाख्यविष्णुम् अघोघविध्वंसकरं जनानाम् अघं हरेशं प्रभजे सदाहं तिष्ठन् स्वधिषिणे परितो विपश्यन् आनन्दयन् स्वानविराममूर्त्या योगं हरग्रामजनान् पुनीते यनन्तकृष्णं वरदेशमीडे भक्तान् जनान् पालनदक्षमेकं विभुं श्रियाश्लीष्यतनुं महान्तं सुपर्णपक्षो परिरोचमानं मनन्तकृष्णं वरदेशमीडे
सूर्यस्य कान्त्या सदृशैर्विराजत् रत्नैः समालङ्कृतवेषभूषं तमो विनाशाय मुहुर्मुहुत्वा मनन्तकृष्णं वरदेशमीडे अनन्त संसार समुद्रतार नौकायितं श्रीपतिमाननाब्जम् अनन्त भक्तेः परिदृश्यमान मनन्त कृष्णं वरदेशमीडे नमन्ति देवाः सततं यमेव किरीटिनं गदिनं चक्रिणं तं वैखानसैः सूरिभिरर्चयन्त मनन्त कृष्णं वरदेशमीडे तनोति देवः कृपया वरान्यो चिरायुषं भूतिमनन्यसिद्धिं तं देवदेवं वरदानदक्षं मनन्तकृष्णं वरदेशमीडे कृष्णं नमस्कृत्य महामुनीन्द्राः स्वानन्दतुष्टा विगतान्यवाचः तं स्वानुभूत्ये भवपाद्मवन्द्यं मनन्तकृष्णं वरदेशमीडे अनन्तकृष्णस्य कृपावलोका दघंहरग्रामजदीक्षितेन सुसूक्तिमालां रचितां मनोज्ञां गृह्णातु देवो वरदेश विष्णुः। श्री अनंत स्तोत्रम् येनेदं जगदखिलं धृतं विधात्रा विश्वं यज्जठरगतं युगान्तकाले यो वेदानवतितमेत्यमस्य रूपं तं देवं शरणमहं गतोऽस्म्यनन्तम् यो लोकानसृजदनाद्यनन्तरूपो विश्वात्मा विगततमो रजोभिरीड्यः घृतो मां कमठवपुमेहिं सृजन्तां तं देवं शरणमहं गतोऽस्म्यनन्तम् यः पृथिवीमसुरभयाद्रसातलस्था मुद्धरतुं खुरनिकरक्षतासुरोघः वाराहिं तनुमभजत्रयीनिवासं स्तं देवं शरणमहं गतोऽस्म्यनन्तम् हैरण्यं कुलिशदृढं पुरा नखाग्रै वक्षो यः सपति विदारयाश्चकार प्रह्लादप्रियहितकृन्नृसिंहरूपा स्तं देवं शरणमहं गतोऽस्म्यनन्तम् स्वरलोकस्थितिकरणाय यो धरित्री त्रेधा विक्रमितुमयाच्चता सुरेशं भूत्वा वामनतनूरीश्वरं सुराणां तं देवं शरणमहं गतोऽस्म्यनन्तम् यः शत्रं निहितपरश्वधेन सर्वं छित्त्वा तत्स्यतजलेन करमपित्र्यं चक्रे विक्रमविभवैकसम्पदीड्य स्तं देवं शरणमहं गतोऽस्म्यनन्तम् यो लोकत्रयवनवह्निमीश्वराणां मीशानो दशवदनं रणे निहन्तुं रामो दाशरथिर भूदुदारवीर्यं स्तं देवं शरणमहं गतोऽस्म्यनन्तम् यः पृथिवीमसुरभरात्तिभङ्गुरार्ता मुद्धरतुं मुसलहलायुधो बभूव कालिन्दीकर्षणदर्शितातिवीर्यं स्तं देवं शरणमहं
गतोऽस्म्यनन्तं कंसादिस्त्रिदशरिपून् पाचिकीर्षुर् यः पृथिव्यामिह यदुनन्दनो बभूव बालार्कयुतिविकसत्सरोजवक्त्रं तं देवं शरणमहं गतोऽस्म्यनन्तं पाषण्डान् कलिकलुषीकृतस्वधर्मा निःशेषं सपदि निराकरिष्णोरिरीशः यः कल्की भवति नितान्तघोररूपं तं देवं शरणमहं गतोऽस्म्यनन्तं श्रीभूमिनीला परिसेव्यमाना मनन्तकृष्णं वरदाख्यविष्णुम् अघोघविध्वंसकरं जनानाम् अघं हरेशं प्रभजे सदाहं तिष्ठन् स्वधिषिणे परितो विपश्यन् आनन्दयन् स्वानविराममूर्त्या योगं हरग्रामजनान् पुनीते यनन्तकृष्णं वरदेशमीडे भक्तान् जनान् पालनदक्षमेकं विभुं श्रियाश्लीष्यतनुं महान्तं सुपर्णपक्षो परिरोचमानं मनन्तकृष्णं वरदेशमीडे सूर्यस्य कान्त्या सदृशैर्विराजत् रत्नैः समालङ्कृतवेशभूषं तमो विनाशाय मुहुर्मुहुत्वा मनन्तकृष्णं वरदेशमीडे अनन्तसंसारसमुद्रतार नौकायितं श्रीपतिमाननाब्जम् अनन्तभक्तेः परिदृश्यमान मनन्तकृष्णं वरदेशमीडे नमन्ति देवाः सततं यमेव किरीटिनं गदिनं चक्रिणं तं वैखानसैः सूरिभिरर्चयन्ता मनन्तकृष्णं वरदेशमीडे तनोति देवः कृपया वरान्यो चिरायुषं भूतिमनन्यसिद्धिं तं देवदेवं वरदानदक्षं मनन्तकृष्णं वरदेशमीडे कृष्णं नमस्कृत्य महामुनीन्द्राः स्वानन्दतुष्टा विगतान्यवाचः तं स्वानुभूत्ये भवपाद्मवन्द्यं मनन्तकृष्णं वरदेशमीडे अनन्तकृष्णस्य कृपावलोका दघं हरग्रामजदीक्षितेन सुसूक्तिमालां रचितां मनोज्ञां गृह्णातु देवो वरदेशविष्णुः। श्री अनन्तस्तोत्रम् येनेदं जगदखिलं धृतं विधात्रा विश्वं यज्जठरगतं युगान्तकाले यो वेदानवतितमेत्यमस्य रूपं तं देवं शरणमहं गतोऽस्म्यनन्तं यो लोकानसृजदनाद्यनन्तरूपो विश्वात्मा विगततमो रजो विरीड्यः घृत्तो मां कमठवपुमेहिं सृजन्तां तं देवं शरणमहं गतोऽस्म्यनन्तं यः पृथिवीमसुरभयाद्रसातलस्था मुद्धरतुं खुरनिकरक्षतासुरोघः वाराहिं तनुमभजत्रयीनिवासं स्तं देवं शरणमहं गतोऽस्म्यनन्तं
हैरण्यं कुलिशदृढं पुरा नखाग्रै वक्षो यः सपति विदारयाश्चकार प्रह्लादप्रियहितकृन्नृसिंहरूप स्तं देवं शरणमहं गतोऽस्म्यनन्तं स्वरलोकस्थितिकरणाय यो धरित्री त्रेधा विक्रमितुमयाच्यता सुरेशं भूत्वा वामनतनूरीश्वरं सुराणां तं देवं शरणमहं गतोऽस्म्यनन्तं यः शत्रं निहितपरश्वधेन सर्वं छित्त्वा तत्स्यतजलेन करमपित्र्यं चक्रे विक्रमविभवैकसम्पदीड्य स्तं देवं शरणमहं गतोऽस्म्यनन्तं यो लोकत्रयवनवह्निमीश्वराणां मीशानो दशवदनं रणे निहन्तुं रामो दाशरथिर भूदुदारवीर्यं स्तं देवं शरणमहं गतोऽस्म्यनन्तं यः पृथिवीमसुरभरात्तिभङ्गुरार्ता मुद्धरतुं मुसलहलायुधो बभूव कालिन्दीकर्षणदर्शितातिवीर्यं स्तं देवं शरणमहं गतोऽस्म्यनन्तं कंसादिस्त्रिदशरिपूनपाचिकीर्षुर् यः पृथिव्यामिह यदुनन्दनो बभूव बालार्कयुतिविकसत्सरोजवक्त्रं तं देवं शरणमहं गतोऽस्म्यनन्तं पाषण्डानकलिकलुषीकृतस्वधर्मा निःशेषं सपदि निराकरिष्णोरिरीशः यः कल्की भवति नितान्तघोररूपं तं देवं शरणमहं गतोऽस्म्यनन्तम्।